मूकं करोति वाचालं पंगुं लंघयते गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवम्। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुरेव महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। सर्वेभ्यः नमस्काराः। सर्वेषां संस्कृतानुरागिणाम् अहम् अभिवन्दनं च करोमि। मया पूर्वं मम्मटाचार्यस्य काव्यप्रकाशग्रन्थात् काव्यप्रयोजनं, काव्यकारणं, लक्षणालक्षणम् इति विषयत्रयम् आधारीकृत्य केचन पाठ्यांशाः यूट्यूब् मध्ये स्थापिताः। इदानीं तस्मादेव काव्यप्रकाशग्रन्थात् पञ्चमोल्लासे उल्लिखितस्य गुणीभूतव्यङ्ग्यकाव्यस्य विषये किञ्चित् वक्तुकामोऽस्मि। यदि पाठः रुचिकरः भवति तर्हि कृपया लैक् कुर्वन्तु एवम् अन्येषां च कृते प्रेषयन्तु, शेर् कुर्वन्तु। वयं काव्यप्रकाशग्रन्थे पश्यामः, तत्र प्रथमोल्लासे मम्मटाचार्यः काव्यस्य लक्षणम् एवं प्रकारेण उपस्थापयति, यथा तददोषौ शब्दार्थौ सगुणा वर्णनं कृते पुनः क्वापि इति। अत्र शब्दार्थयोः समप्राधान्यं स्वीक्रियते। काव्ये अर्थवैचित्र्यं शब्दसौष्ठवं च आश्रित्य तस्य भेदत्रयं मम्मटाचार्येण उल्लिखितं, यथा उत्तमकाव्यं, मध्यमकाव्यं, अधमकाव्यं चेति। तत्र उत्तमकाव्यस्य लक्षणं भवति वाच्यातिशायिनी व्यङ्ग्ये ध्वनिस्तत् काव्यमुत्तमम् इति। यत्र वाच्यार्थापेक्षया व्यङ्ग्यार्थस्य चमत्कारः अतिशयः भवति तत्र उत्तमकाव्यं स्वीक्रियते, तत् ध्वनिकाव्यम् इत्यपि उच्यते। परन्तु यत्र वाच्यार्थव्यङ्ग्यार्थयोः मध्ये वाच्यार्थस्य चमत्कारिता भवति, व्यङ्ग्यार्थः तत्र गौणत्वेन तिष्ठति, तत्र गुणीभूतव्यङ्ग्यकाव्यम् अङ्गीक्रियते। तदेव उच्यते मम्मटेन, अतादृशी गुणीभूतव्यङ्ग्यं व्यङ्ग्ये तु मध्यमम् इति। पुनः यत्र गुणालङ्कारयोः प्राधान्यं भवति तत् चित्रकाव्यम्, अवरकाव्यं वा अधमकाव्यम् इति कथ्यते। तत् द्विविधं भवति, शब्दचित्रम्, अर्थचित्रम्। तदेव उच्यते मम्मटेन, शब्दचित्रम्, अर्थचित्रम्, अव्यङ्ग्यं, त्वपरं, स्मृतम् इति। एवम् एतेषु त्रिषु भेदेषु मम्मटाचार्यः काव्यप्रकाशस्य चतुर्थोल्लासे ध्वनिप्रपञ्चं समुपस्थाप्य पञ्चमोल्लासे गुणीभूतव्यङ्ग्यकाव्यस्य भेदोपभेदान् प्रदर्शयति। तत्र गुणीभूतव्यङ्ग्यकाव्यस्य 8 भेदाः अङ्गीकृताः, यथा कारिकायां मम्मटेन उक्तम्, अगूढम् अपरस्याङ्गं वाच्यसिद्ध्यङ्गमस्फुटं संदिग्धतुल्यप्राधान्ये काक्वाक्षिप्तम् असुन्दरम् व्यङ्ग्यम् एवं गुणीभूत व्यङ्ग्यस्याष्टौ भेदाः स्मृताः। अर्थात् गुणीभूत व्यङ्ग्यकाव्यस्य 8 भेदाः भवन्ति। ते एवं सन्ति: अगूढम्, अपरस्याङ्गं, वाच्यसिद्ध्यङ्गम्, अस्फुटं, संदिग्धप्राधान्यं, तुल्यप्राधान्यं, काक्वाक्षिप्तम्, असुन्दरम् इति भेदैः। एतेषां सर्वेषामपि गुणीभूतव्यङ्ग्यकाव्यानां सलक्षणोदाहरणानि तत्र प्रदर्शितानि वर्तन्ते। तेषां पर्यालोचनं कुर्मः। तत्र आदौ अगूढं नाम गुणीभूतव्यङ्ग्यम्। अगूढम् इत्यस्य कः अर्थः? गूढं नाम गुप्तं, गोपने स्थितं वा। न गूढम्, अगूढं, तस्य विपरीतं भवति।
अतिस्फुटम् अत्यधिकं प्रकाशितं वा इत्यर्थः। यत्र काव्यश्रवणसमनन्तरम् एव कश्चन असहृदयः सामान्यजनः पंडितः न भवति, सः व्यङ्ग्यं झटिति ज्ञातुं शक्नोति, तत्र अगूढं नाम गुणीभूतव्यङ्ग्यं स्वीक्रियते। मम्मटाचार्यः वृत्तौ लिखति, कामिनी कुचकलशवत् गूढं च मत् करोति, अगूढं तु स्फुटतया वाच्यायमानम् इति गुणीभूतम् एव इति। अर्थात् कामिन्याः कुचद्वयस्य वस्त्राञ्चलेन किञ्चित् गूढतया निबन्धनं यथा चारुत्वं सम्पादयति, तथैव व्यङ्ग्यार्थस्य किञ्चिदेव स्फुटत्वं किञ्चिच्च गूढत्वं रमणीयं भवति। अस्मिन् प्रसङ्गे झलकीकरकारेणापि एकः श्लोकः उच्यते, यथा नान्ध्रे पयोधर इवातितरां प्रकाशः, नो गुर्जरिस्तनैवातितरां निगूढः, अर्थो गिराम् अपिहितः पिहितश्च कश्चित्, सौभाग्यमेति मरहट्टवधूकुचाभः। अर्थात् आन्ध्रप्रदेशस्य रमणीनां पयोधर इव अतितरां प्रकाशः व्यङ्ग्यार्थः न भवेत्, न च गुर्जरदेशस्य रमणीनां पयोधर इव अतितरां निगूढः स्यात्, अपितु मरहट्टवधूनां कुचकान्तिसमानः किञ्चित् पिहितः किञ्चिच्च अपिहितः, सः गिरामर्थः व्यङ्ग्यार्थः सौभाग्यम् एति, तस्य एव प्राधान्यं भवति। तथ्यमिदं साहित्यदर्पणस्य लक्ष्मीटीकायामपि उक्तं वर्तते। तथा साहित्यदर्पणस्य लक्ष्मीटीकायाम् उक्तम्, अनुद्धृष्टः शब्दैरथ च रचनातः स्फुटरसाः, पदानाम् अर्थात्मा जनयति कवीनां बहुमुदम्, यथा किञ्चित् किञ्चित् पवनचलचेलां चलतया, कुचद्वन्द्वं कान्तिं किरति न तथोद्घाटितमुराः। यथा उद्घाटितं उरः वक्षस्थलं सौन्दर्यम् आपादयितुं शक्नोति, ततोपि अत्यधिक सौन्दर्यम् आपादयितुं शक्नोति किञ्चित् पिहितं किञ्चिच्च अपिहितं वक्षस्थलं। व्यङ्ग्यार्थः अपि तथैव किञ्चित् पिहितः किञ्चित् अपिहितः सौन्दर्यम् आपादयति, तस्य च प्राधान्यं भवति। यत्र व्यङ्ग्यार्थः अत्यधिकस्फुटतया प्रकाश्यते, असहृदयाः अपि तद् ज्ञातुं सामान्यज्ञानेन ज्ञातुं शक्नुवन्ति, तत् व्यङ्ग्यं सः व्यङ्ग्यार्थः अगूढः भवति इति हेतोः तस्य अप्राधान्यं। व्यङ्ग्यार्थस्य च अप्राधान्ये तत् गुणीभूतव्यङ्ग्यकाव्यम् इति अङ्गीक्रियते पण्डितैः। एवम् अगूढं व्यङ्ग्यं भवति। गुणीभूतव्यङ्ग्यकाव्यं यदा अगूढं भवति, तस्य उदाहरणत्रयं मम्मटाचार्येण काव्यप्रकाशस्य पञ्चमोल्लासेऽस्मिन् उल्लिखितं। तत्र आदौ अर्थान्तरसङ्क्रमितवाच्यध्वनेः अगूढत्वम् उच्यते। द्वितीयोदाहरणे अत्यन्ततिरस्कृत विवक्षितान्यपरवाच्यध्वनेः अगूढत्वं स्वीक्रियते। तृतीयोदाहरणे अर्थशक्त्योद्भव संलक्ष्यक्रमरूप व्यवक्षिता न्यपरवाच्यध्वनेः अगूढत्वं स्वीक्रियते। एतेषाम् उदाहरणानि क्रमशः पश्यामः। तत्र आदौ अर्थान्तरसङ्क्रमितवाच्यध्वनेः अगूढत्वं तथा
तप्त शुचिव्यधव्यतिकरेण युनक्ति कर्णौ कांची गुणग्रथन भाजन मेव सोऽस्मि जीवन्न सम्प्रति भवामि किमावहामि। श्लोकं पुनः पश्यामः। यस्या सुहृत्कृततिरस्कृतिरित्यतप्त शुचिव्यधव्यतिकरेण युनक्ति कर्णौ कांची गुणग्रथन भाजनमेव सोऽस्मि जीवन्न सम्प्रति भवामि किमावहामि। अन्वयं पश्यामः। यस्य असुहृत्कृततिरस्कृतिः एत्य कर्णौ तप्तशुचिव्यधव्यतिकरेण युनक्ति स सम्प्रति कांची गुण ग्रथन भाजनम अस्मि जीवन न भवामि किम आवहामि इति। इयम् उक्तिः अर्जुनस्य अस्ति। अज्ञातवास समये विराट राज्ये कीचकेन पीडिता द्रौपदी यदा स्व पराभवं बृहन्नला रूपधारिणे अर्जुनाय निवेदयति तत् समीपे आगत्य श्रावयति तदा किं कर्तव्य विमूढः अर्जुनः एवं प्रकारेण वदति। यस्य मम असुहृत् कृत तिरस्कृतिः, असुहृत् नाम शत्रुः, तेन कृता या तिरस्कृतिः तिरस्कारः सा एत्य संप्राप्य अत्र आगत्य मम कर्णौ श्रोत्रे तप्तशुचि व्यधव्यतिकरेण तप्ता उष्णीकृता या शुचि लौहसलाका तया व्यधः वेधः इति तप्तशुचि व्यधः तस्य व्यतिकरः पौनः पुण्यं तेन तप्तशुचि व्यधव्यतिकरेण युनक्ति संबध्नाति स एषः अहं सम्प्रति अधुना कांची गुणग्रथन भाजनम् इत्युक्ते कांच्याः मेखलायाः करधन्याः वा यः गुणः रज्जुः सूत्रं वा तस्य ग्रथनं गुम्फनम् इति कांची गुणग्रथनं भवति। तस्य तद्रूपस्य कर्मणः कांची गुणग्रथन रूपस्य कर्मणः भाजनं पात्रम् अहम् अस्मि। अतः अस्मात् कारणात् जीवनं धारयन् अपि न भवामि न तिष्ठामि अश्लाघ्य जीवनः अस्मि इति अर्थः। किम् आवहामि किं वा करोमि किमपि कर्तुं न शक्नोमि इति अर्थः। अर्जुनस्य असुहृत् भवति कीचकः। तेन द्रौपद्याः अवमाननं कृत्वा अर्जुनसदृशस्य वीरस्य तिरस्कारः कृतः। इयमेव तिरस्कृतिः तप्तशुचि सदृशी अर्जुनस्य कर्णभेदं करोति। सर्वं ज्ञात्वापि सः अर्जुनः किमपि कर्तुं न शक्नोति। इत्थं पौनः पुण्येन द्रौपदी मुखात् कीचकस्य विषये श्रुत्वा अर्जुनः आत्मग्लानिम् अनुभवति। तत्र उषित्वा केवलं नारीणां मेखलासूत्रगुम्फनम् एव तस्य प्रधानं कार्यं समपद्यते। अतः सः जीवन् अपि आत्मानं मृतम् इति मनुते। किमावहामि इति कथनेन तस्य किं कर्तव्य विमूढता ज्ञायते। अत्र कर्णभेद प्रसंगे भट्टवामनाचार्येण झलकीकरटीकायां स्वतंत्र विचारः प्रस्तुतः। प्राचीन काले
शरणागतस्य शत्रोः तप्तलोहशलाकया कर्णवेधः देशाचारसिद्धः आसीत्। अर्थात रणक्षेत्रे ये शत्रवः पराजिताः अभूवन् ते सर्वेपि विजितस्य राज्ञः समीपे आगत्य स्वकर्णवेधं कुर्वन्तः आसन्। अर्जुनस्य मतानुसारं यस्य इत्युक्ते मम अर्जुनस्य प्राक् ईदृशः प्रभावः आसीत् यं नामश्रवणमात्रेण शत्रवः स्वमुखेन एव आत्मानं धिक्कुर्वन्तः स्वहस्तेन एव कर्णकृत तप्तलोहशलाका वेधाः सन्तः शरणम् आयान्ति स्म। इदानीं सः एषः अहम् अर्जुनः कीचककृत तिरस्काररूप तप्तशलाकया स्वयं बिद्धः अस्मि इति श्लोकस्य भावार्थः। समन्वयं पश्यामः। अस्मिन् श्लोके जीवन् इति पदं प्रयुक्तं। तत्पदं श्लाघ्यजीवित्वरूपे अर्थान्तरे संक्रमितवाच्यं भवति। तस्य च मरणम् एव श्रेयः इति व्यङ्ग्यार्थः आगच्छति। सः व्यङ्ग्यार्थः आसहृदयैः अपि झटिति संवेद्यः भवति इति हेतोः तस्य अगूढत्वम् उच्यते। अत्र अगूढत्वात् व्यङ्ग्ये तथा गूढता नास्ति इति हेतोः अगूढव्यङ्ग्यं गुणीभूतव्यङ्ग्यं वा इति स्वीक्रियते। एवं प्रकारेण द्वितीयम् एकम् उदाहरणम् अगूढं गुणीभूतव्यङ्ग्यम् इत्यस्य उदाहरणत्वेन प्रस्तूयते। तत्र अत्यन्त तिरस्कृत विवक्षिता न्यपरवाच्यध्वनेः अगूढत्वं प्रदर्श्यते। श्लोकः एवम् अस्ति। उन्निद्रकोकनदरेणुपि संगिताङ्गाः गायन्ति मञ्जु मधुपाः गृहदीर्घिकासु एतच्चकास्ति चरवेर्नवबन्धुजीव पुष्पच्छदाभमुदयाचलचुम्बिबिम्बम्। श्लोकं पुनः पश्यामः। उन्निद्रकोकनदरेणुपि संगिताङ्गा गायन्ति मञ्जुमधुपाः गृहदीर्घिकासु एतच्चकास्ति चरवेर्नवबन्धुजीव पुष्पच्छदाभमुदयाचलचुम्बिबिम्बम्। अत्र अस्मिन् श्लोके प्रातःकालस्य वर्णना क्रियते। प्रातःकाले दृश्यद्वयम् अत्र उपस्थापितम्। अन्वयं पश्यामः आदौ। उन्निद्रकोकनदरेणुपि संगिताङ्गाः मधुपाः गृहदीर्घिकासु मञ्जु गायन्ति इति प्रथमं वाक्यम्। एतच्च रवेः नवबन्धुजीव पुष्पच्छदाभम् उदयाचलचुम्बी बिम्बं चकास्ति इति द्वितीयं वाक्यम् अन्वयश्च। व्याख्यानं पश्यामः। नायकेन सह रात्रौ अधिकसमयं यावत् रतिक्रीडां कृत्वा कापि नायिका क्लान्ता प्रातःकाले उत्थातुं विस्मरति। उत्थापनसमयः तया न ज्ञायते। अस्मिन्नेव समये रतिक्लान्त्या प्रबोधनसमयं न ज्ञात्वा शयनरतां तां नायिकां प्रति कापि सखी आगत्य एवं प्रकारेण वदति। उन्निद्रकोकनदरेणुपि संगिताङ्गाः
गायन्ति मंजु मधुपाः गृहदीर्घिकासु एतच्चकाष्टिचरबेर नवबन्धु जीव पुष्पच्छदाभमुदया चलचुम्बि बिम्बम् इति। प्रतिपदार्थं पश्यामः। उन्निद्र कोक नदरेणु पिसंगितांगाः इति भ्रमरस्य विशेषणपदम् इदम् अस्ति। उन्निद्रं विकसितं यत् कोकनदं रक्तपद्मं तस्य रेणुना परागेण पिशंगितानि रक्तकृष्णयोः मिश्रणेन पिशंगवर्णयुक्तानि अंगानि येषां तथाभूताः मधुपाः भ्रमराः गृहदीर्घिकासु गृहवापीषु गृहपुष्करिणीषु मंजु मनोहरं गायन्ति गुञ्जारवं कुर्वन्ति। एतत् उदयाचले दृश्यमानं रवेः सूर्यस्य नवबन्धुजीवपुष्पच्छदाभम् इत्युक्ते नवस्य नूतनस्य बन्धुजीवपुष्पच्छदस्य नूतनतया विकसितस्य बन्धुजीवपुष्पच्छदस्य बन्धुजीवाक्ष पुष्पपत्रस्य आभा कान्तिः यस्मिन् तत् तादृशम् उदयाचलचुम्बी उदयाचलः पूर्वदिग्बलयः यत्र सूर्यस्य उदयः भवति तम् उदयाचलं चुम्बति स्पृशति यत् तत् बिम्बं मण्डलं चकास्ति प्रकाशते इति। प्रातः कालस्य रमणीय वर्णना अत्र क्रियते कविना। सूर्ये उदिते सति गृहस्य समीपे याः पुष्करिण्यः आसन् तासु पुष्करिणीषु रक्तपद्मानि विकसितानि दृश्यन्ते स्म। तत्रापि मदमत्त भ्रमराणां क्रीडनेन पद्मगत रक्तरेणवः भ्रमराणाम् उपरि पतन्ति। तेन भ्रमराणां कृष्णवर्ण शरीरं रक्त रजोमिश्रितं पिशंगवर्णं बिभ्रति। एतादृशाः रक्तकृष्ण मिश्रणवर्णयुक्ताः भ्रमराः प्रातः काले गुञ्जारवं कुर्वन्ति इति सूच्यते। तथैव पूर्वस्यां दिशि सूर्यस्य मण्डलम् अपि प्रकाशते। कीदृशं तन्मण्डलम् इत्युक्ते तत्र उच्यते बन्धुजीवपुष्पस्य यत् पत्रं भवति तस्य पत्रस्य कान्तेः सदृशं मण्डलम् इति। बन्धुजीवपुष्पस्य विषये किञ्चित् उच्यते अमरकोशे। रक्तकस्तु बन्धूको बन्धुजीवकः इति पुष्पविशेषः। हिंदी भाषायां बन्धुजीवपुष्पस्य नाम दोपहरिया इति कथ्यते। आंग्ले च स्कारलेट मैलो इति कथ्यते। सूर्यस्य हनुमतः च पूजार्थम् अस्य पुष्पस्य उपयोगः क्रियते। अस्य बन्धुजीवपुष्पस्य यत् पत्रं भवति तस्य पत्रस्य आभा कान्तिः यथा भवति पूर्वस्यां दिशि उदयाचले उदयं प्राप्तस्य सूर्यस्य यत् मण्डलं तस्य मण्डलस्य कान्तिः तथैव वर्तते। एवं प्रकारेण वाक्यद्वयम् उक्त्वा सखी नायिकां प्रति वदति प्रातःकालः समागतः उत्तिष्ठतु इति। अत्र व्यङ्ग्यार्थः कथमस्ति तच्च कथं व्यङ्ग्यम् अगूढमस्ति इति पश्यामः। अत्र उदयाचलचुम्बी इति पदं पश्यामः। अस्मिन् पदे रविबिम्बम् उदयाचलं चुम्बति इति वाच्यार्थः बुध्यते, स च मुख्यार्थः। परन्तु अचेतने रविबिम्बे चुम्बनरूपचेतनक्रियायाः अन्वयः न सम्भवति। अतः मुख्यार्थस्य बाधा जायते। ततः सामान्य विशेष भाव संबंधेन
चुंबती इति अस्मात् पदात् उदयाचल रविबिम्बयोः संयोगः एव भवति इति अर्थः लक्षणया आगच्छति। प्रातःकालः समागतः इति वक्तुः प्रयोजनं व्यङ्ग्यं भवति। रविबिम्बम् उदयाचलं चुम्बति इति कथनेन प्रातःकालः समागतः इति कश्चन व्यङ्ग्यार्थः अस्मात् वाक्यात् ज्ञायते। एवम् अत्र चुम्बति इति यः शब्दार्थः सः अत्यन्त तिरस्कृतः सन् अर्थान्तरं प्रतिपादयति इति अत्यन्त तिरस्कृतः विवक्षिता न्यपरवाच्यध्वनिः स्वीक्रियते। अत्र प्रातःकालः समागतः इति यः व्यङ्ग्यार्थः असहृदयैः अपि झटिति ज्ञातुं शक्यते इति हेतोः व्यङ्ग्यम् अगूढम् अगूढत्वाच्च गुणीभूतव्यङ्ग्यम् इति अत्र स्पष्टतया ज्ञायते। एवं प्रकारेण तृतीयम् उदाहरणं पश्यामः, यत्र अर्थशक्त्युद्भव संलक्ष्य क्रमरूप विवक्षिता न्यपरवाच्यध्वनेः अगूढत्वं प्रदर्श्यते। अत्रासीति फणिपाशबन्धनविधिः शक्त्या भवद्देवरे गाढं वक्षसि ताडिते हनुमता द्रोणाद्रिरत्राहृताः दिव्यैरिन्द्रजिदत्र लक्ष्मणशरैः लोकान्तरं प्रापिताः केनाप्यत्र मृगाक्षिरक्षसपतेः कृत्ता च कण्ठाटवी। अत्रासीति फणिपाशबन्धनविधिः शक्त्या भवद्देवरे गाढं वक्षसि ताडिते हनुमता द्रोणाद्रिरत्राहृताः दिव्यैरिन्द्रजिदत्र लक्ष्मणशरैः लोकान्तरं प्रापिताः केनाप्यत्र मृगाक्षिराक्षसपतेः कृत्ता च कण्ठाटवी। यमुक्तिः रामचन्द्रस्य सीतां प्रति भवति। अन्वयं पश्यामः, व्याख्यानम् अनन्तरं कुर्मः। हे मृगाक्षी, अत्र फणिपाशबन्धनविधिः आसीत्। अत्र शक्त्या भवद्देवरे वक्षसि गाढं ताडिते हनुमता द्रोणाद्रिः आहृताः। अत्र इन्द्रजीत् दिव्यैः लक्ष्मणशरैः लोकान्तरं प्रापितः। अत्र केनापि राक्षसपतेः च कण्ठाटवी कृता। श्लोकस्य व्याख्यानम् इदानीं पश्यामः। पद्यमिदं राजशेखरकृते बालरामायणम् इति नाम्नि नाटके 10मे अंके विद्यते। रावणं हत्वा विमानमार्गेण अयोध्याम् आगच्छतः सीतां प्रति रामस्य उक्तिः इयम् अस्ति। तत्र रामचन्द्रः यस्मिन् युद्धक्षेत्रे रामरावणयोः युद्धं प्रचलितम् आसीत् तत् युद्धक्षेत्रं प्रदर्श्य तस्मिन् युद्धक्षेत्रे चतुर्णां स्थलानाम् उल्लेखनं करोति। येषु स्थलेषु विशिष्टाः घटनाः घटिताः। तत्र प्रथमं स्थलं प्रदर्श्य रामचन्द्रः एवम् उल्लिखति। अत्र रणाङ्गणे एकस्मिन् स्थाने फणिपाशबन्धनविधिः, फणिपाशः नाम नागपाशः,
तेन यद् बन्धनम् उद्दानं तस्य विधिः तस्य विधानम् इत्युक्ते रामलक्ष्मणयोः नागपाशबन्धनरूपकस्य कर्मणः विधानम् आसीत् अभवत् इति प्रथमं स्थलं प्रदर्शयति, यत्र रामलक्ष्मणयोः नागपाशबन्धनविधिः आसीत्। द्वितीयं स्थलं प्रदर्शयति, अत्र युद्धभूमेः स्थानान्तरे शक्त्या आयुधविशेषेण भवद्देवरे भवत्याः सीतायाः देवरे, देवरः इत्युक्ते पतेः कनिष्ठभ्राता इति उच्यते, तस्मिन् कनिष्ठभ्रातरि लक्ष्मणे वक्षसि हृदये गाढं दृढं ताडिते सति हनुमता मारुतनन्दनेन द्रोणाद्रिः द्रोणपर्वतः यत्र विशल्यकरण्यौषधम् आसीत् सः पर्वतः आहृतः आनीतः इति द्वितीयं स्थलं, यत्र लक्ष्मणशक्तिभेदनं कृतम् आसीत्, हनुमता च द्रोणाद्रिः आनीतः। एवं तृतीयं स्थलं प्रदर्शयति, अत्र अन्यत्र तृतीयस्थले दिव्यैः लक्ष्मणशरैः लक्ष्मणस्य बाणैः इन्द्रजित् रावणपुत्रः लोकान्तरं स्वर्गं प्रापितः, लक्ष्मणेन इन्द्रजित् हतः इत्यर्थः। एवं चतुर्थं स्थलं प्रदर्शयति, अत्र स्थलविशेषे केनापि मया रामेण इत्यर्थः राक्षसपतेः रावणस्य कण्ठाटवी कण्ठरूपा अटवी दशकण्ठाः इत्यर्थः कृता खण्डिता इति रामचन्द्रः रावणम् अस्मिन् स्थले हतवान् इति तत् स्थलं विशिष्टतया प्रदर्शयति रामचन्द्रः सीताम्। शार्दूलविक्रीडितछन्दसा श्लोकोऽयं रचितः। रामायणयुद्धभूमौ याः घटिताः तत् सर्वं रामेण अत्र प्रतिपाद्यते। रामलक्ष्मणयोः नागपाशबन्धनघटितस्थलं, लक्ष्मणस्य शक्त्यस्त्रभेदनघटितस्थलं, हनुमता यत्र द्रोणाद्रिः आनीतः तत् स्थलं, इन्द्रजितः वधस्थलं च। एवम् अन्ते रामचन्द्रेण दशाननस्य रावणस्य संहारः यस्मिन् स्थले कृतं तत् स्थलं प्रदर्श्यते। इदानीम् अत्र व्यङ्ग्यार्थः कः अस्ति इति पश्यामः। अत्र केनापि इति पदेन मया रामेण इति व्यङ्ग्यार्थः ज्ञायते। स च व्यङ्ग्यार्थः विवक्षितान्यपरवाच्यः संलक्ष्यक्रमः अर्थशक्तिमूलः वस्तुना वस्तुरूपो भवति। वस्तुतः केन इति पदम् अनिर्धारित विशेषत्वेन स्वीक्रियते, तस्य शक्तौ मया इत्यर्थः आयाति। स च प्रसिद्धिवशात् अगूढः साधारणजनग्राह्यः भवति। इत्थम् अत्र व्यङ्ग्यस्य गुणीभूतत्वम् एव स्वीक्रियते। अत्र केनापि इति स्थाने तस्यापि इति पाठे वर्णनीयवस्तुनः रामस्य उत्कर्षता ज्ञातुं शक्यते, तेन च ध्वनित्वं समाम्नातं भवति इति मम्मटः वृत्तौ स्पष्टं प्रतिपादयति। एवं प्रकारेण अत्र अगूढम् इति गुणीभूतव्यङ्ग्यं यद्वर्तते तस्य उदाहरणत्रयं मम्मटाचार्येण पञ्चमोल्लासे प्रतिपादितं। भवन्तः सर्वे पुनः पुनः वीडियो एतद् यद्वर्तते तत् श्रुत्वा अवबोधनं कुर्वन्तु। ये छात्राः साहित्यस्य भवन्ति तेषां कृते कदाचित्
पाठः अयम् उपकाराय स्यादिति मे मनसि दृढीयान् विश्वासः। यदि पाठः पुनः वदामि, यदि पाठः रुचिकरः अस्ति भवन्तः शृण्वन्तु। पुनः सर्वेषां कृते अन्ये ये इच्छुकाः भवन्ति साहित्यशास्त्रस्य अध्ययनार्थं तेषां कृतेपि प्रेषयन्तु, फॉर्वर्ड कुर्वन्तु इति उक्त्वा अहम् अत्र मम कथनं स्थापयामि। अग्रे गुणीभूतव्यङ्ग्यकाव्यस्य अन्ये ये भेदप्रभेदाः भवन्ति तान् उपस्थापयिष्यामि। धन्यवादाः।